नमो नमः। सुप्रभातं। भवतां सर्वेषां स्वागतं। मङ्गलेन आरम्भः। ॐ ब्रह्मा रुद्रकुमारः हरिवरुणयमाः वह्निरिन्द्रः कुबेरः चन्द्रादित्यौ सरस्वती उदधि युगनगाः वायुर्विभुजङ्गाः सिद्धा नद्योऽश्विनौ श्रीः दिदि दितिरदितिसुताः मातरश्चण्डिकाद्याः वेदास्तीर्थानि यज्ञाः गणवसुमनयः पान्तु नित्यं ग्रहाश्च मनवे वाचस्पतये शुक्राय पराशराय ससुताय चाणक्याय च विदुषे नमोऽस्तु नयशास्त्रकर्तृभ्यः सकलार्थशास्त्रसारं जगति समालोक्य विष्णुशर्म इदं तन्त्रैः पञ्चभिः एतत् चकार सुमनोहरं शास्त्रम्। अनुवर्तयामः अस्माकं पठनं पञ्चतन्त्रं नामकम्। अत्र भवन्तः जानन्ति यत् विश्वस्तः भवति हिरण्यकः, विश्वासं करोति। पुनः न केवलं तत् मैत्रीवर्धनं भवति इदानीं काकस्य अपि। अनन्तरम् अनन्तकाले काकस्य पक्षमध्ये प्रविष्टः तेन सह सर्वदा एव गोष्ठीं करोति। इदानीम् इत्युक्ते यावत् विश्वासं प्राप्नोति तेन पक्षद्वयं जानन्ति किल भवन्तः खगस्य पक्षिणः पक्षद्वयं जानन्ति तत्र सुखेन विश्वस् विश्वस्त विश्वस्तो भूत्वा तथा गोष्ठीं करोति। अथ अन्यस्मिन् नहनि इत्युक्ते अन्यस्मिन् दिने इति अन्यस्मिन् दिने वायसः काकः अश्रुपूर्णनयनः इत्युक्ते अश्रुपूर्णनयनः खिन्नः दुःखितः भवति काकः। समभ्येत्य इत्युक्ते समीपम् आगत्य सगद्गदं तमुवाच। यदा दुःखम् अनुभवति तदा वचनं कथं निस्सरति मुखात्, स्पष्टं नागच्छति किल, सगद्गदं वचनं बहिरागच्छति किल। ततः तादृशवचनेन किं वदति काकः, भद्रहिरण्यक। भद्र इत्युक्ते हितं चिन्तयति, मङ्गलकारकः इति मित्रम् उद्दिश्य एव भद्र इति वदन्ति सर्वदा। हिरण्यक, हे मित्र हिरण्यक, विरक्तिः सञ्जाता, मम वैराग्यं दुःखं च सञ्जाता मे साम्प्रतं। साम्प्रतम् इत्युक्ते इदानीं देशस्य अस्य उपरि, अस्य देशस्य उपरि इत्युक्ते एतस्य देशस्य उपरि मम विरक्तिः विरागः सञ्जाता, विरक्तिः सञ्जाता इति वदति। वैराग्यं सञ्जातं तत् तस्मात् कारणात् अन्यत्र गमिष्यामि, यास्यामि इत्युक्ते गमिष्यामि अन्यत्र। दृश्यते किल एतत् पुस्तकम्? आं महोदय। महोदय। अस्ति, धन्यवादः। हिरण्यकः आह भद्र, किं विरक्तेः कारणं, किं कारणं विरक्तेः, वैराग्यस्य कारणं किम्, एतस्य देशस्य उपरि वैराग्यस्य कारणं किं। तदा काकः आह, स आह इत्युक्ते काकः आह, भद्र श्रूयताम् इत्युक्ते शृणोतु, अत्र देशे महती अनावृष्टिः सञ्जाता। तया महत्या अनावृष्ट्या किं भवति, दुर्भिक्षं भवति। दुर्भिक्षं भवति नाम दुर्भिक्षं सञ्जातं भवति। दुर्भिक्षत्वात् किं भवति, जनः बुभुक्षा पीडितः भवति। दुर्भिक्षत्वात् यदा जनः बुभुक्षा पीडितः भवति तत्र किमपि आहारं ददाति वा कस्मैचित्, बलिम् इत्युक्ते आहारं, कोऽपि बलिमात्रमपि न प्रयच्छति, किञ्चिदपि आहारं न प्रयच्छति। अपरं न केवलं तत्, अपरं गृहे गृहे बुभुक्षितजनैः
ये बुभुक्षितजनैः ते आहार अन्वेषणाय किं कुर्वन्ति? पक्षिणां खादनेन उत्सुकाः भवन्ति। अतः ते किं कुर्वन्ति? विहङ्गानां बन्धनार्थं, पक्षिणां बन्धनाय पाशाः प्रगुणीकृताः सन्ति। नाम प्रसार्य सिद्धाः कुर्वन्ति पाशाः तैः कैः बुभुक्षितजनैः। किमर्थं विहङ्गानां बन्धनम्? आहारार्थं पाशाः प्रगुणीकृताः सन्ति। इत्युक्ते तत्र सर्वं जालं पाशं यत् विहङ्गानां बन्धनं भवति तादृशसामग्रीं सर्वे तत्र स्थापयन्ति। यदा सामग्री सर्वे तत्र सिद्धाः कुर्वन्ति, स्थापयन्ति, तस्य अर्थः अस्ति पाशाः प्रगुणीकृताः इति अर्थः अस्ति। अहमपि आयुष्येषतया पाशेन बद्धः उद्धरितः अस्मि। अहं दिष्ट्या इत्युक्ते सौभाग्यकारणात् कथञ्चित् पाशेन बद्धः एव आसम्, परन्तु उद्धरितः अस्मि। किमर्थम् उद्धरितः अस्मि पाशबन्धनात्? आयुष्येषतया इत्युक्ते किञ्चित् आयुः अवशिष्टम् इति मन्ये। इत्युक्ते मम दिष्ट्या इत्युक्ते लकीली फार्चुनेट्ली दिष्ट्या अहम् उद्धरितः अस्मि पाशबन्धनात् इति वदति। एतदेव विरक्तेः कारणम्। इत्युक्ते सर्वदा यदि प्राणस्य हानिः भवति, सर्वदा एतादृशस्थितिः भवति, तत्र विरक्तिः भवति जीवने। विरक्तेः कारणं भवति। यस्य कष्टानि भवन्ति, अपायाः विपत्तयः भवन्ति, तत्र विरक्तिः भवति इति काकः वदति। एतदेव विरक्तेः कारणं। किं कारणं विरक्तेः इति प्रश्नः किल? किं कारणं विरक्तेः इति प्रश्नः। उत्तरम् एतद् विरक्तेः कारणम् इति वदति। तेन कारणेन अहं विदेशं चलितः इति बाष्पमोक्षं करोति। यदा विदेशं गच्छामि, एतत् त्यजामि, त्यागसमये बाष्पमोक्षं दुःखं भवति। अतः अश्रुमोचनं करोति नयनाभ्यां, नयनात् प्रायः बाष्पमोक्षं करोमि। हिरण्यकः आह अथ भवान् क्व प्रस्थितः? अत्रापि मुद्रणदोषमस्ति, भवान् इति अस्ति। भवान् क्व प्रस्थितः इति वदति। भवान् क्व प्रस्थितः इति अस्ति, अत्र अस्ति। भवान् क्व प्रस्थितः इति प्रश्नः अस्ति। अत्रापि अस्ति किल? अथ भवान् क्व प्रस्थितः? एतादृशं सरलमपि संस्कृतं सम्यक् अस्ति। एतत् भवान् प्रस्थानं करोति, प्रतिष्ठति इत्युक्ते दूरप्रयाणप्रस्थानं यदा भवति तदा क्व प्रस्थितः इति प्रश्नः। कुत्र? क्व इत्युक्ते कुत्र? सः आह, काकः आह, अस्ति दक्षिणापथे वनगहनमध्ये। वनगहनम् इत्युक्ते अतीव निबिडवनं, दुर्गमवनमध्ये महासरः भवति। महासरः इत्युक्ते महाजलाशयः, यत्र जलस्य आशयः भवति, सरः, महासरः, बिग् लेक्। सो एतदपि अस्माकं उपयोगार्थं संस्कृतसम्भाषणमध्ये महासरः, जलाशयः इति। तत् दक्षिणापथे वनगहनमध्ये महासरः। तत्र त्वत्तः अधिकः परमसुहृत् इत्युक्ते भवान् अपि मम मित्रमेव, परन्तु भवतः अपि अधिकः सुहृत्, परमसुहृत् अन्यः एकः अस्ति मम इति वदति। त्वत्तोऽधिकः इत्युक्ते भवतः अपि अधिकः सुहृत्, मित्रम् एकं मम
तसः कूर्मः कच्छपः तस्य नाम मन्तरकः। मन्तरकः नाम त्वत्तोदिकः परमसुहृत् कूर्मः। स च मम मत्स्य मांसखण्डानि दास्यति। इत्युक्ते मम आहारं दास्यति, मह्यम् आहारं दास्यति। तद् भक्षणात् तेन सह सुभाषितगोष्ठी सुखम् अनुभवन् सुखेन कालं नेष्यामि। कुत्र गच्छति, कथं निवसति, कथं प्राणरक्षणं कथम् इत्युक्ते एवं कालं नेष्यामि। नाहम् अत्र विहङ्गानां पाशबन्धनेन क्षयं द्रष्टुम् इच्छामि। अत्र अत्र मम अन्ये अन्येषां विहङ्गानाम् अत्र सर्वेषामपि क्षयम् अथवा विनाशं द्रष्टुम् अहं न शक्नोमि, न इच्छामि। अत्र न अहम् अत्र विहङ्गानां विनाशं द्रष्टुम् इच्छामि इति अस्ति। केन कारणेन? पाशबन्धनेन। उक्तं च अनावृष्टिहते देशे शस्ये च प्रलयं गते धन्यास्तात न पश्यन्ति देशभङ्गं कुलक्षयम्। अनावृष्टिहते देशे तादृशे देशे यत्र अनावृष्टि पीडितः भवति देशः, सति सप्तमी, यदा देशे अनावृष्टिः भवति तदा रिसोर्सेस् अपि प्रलयं गते, विनाशं गते, धान्यं धनधान्यं सर्वं प्रलयं गते विनाशं प्राप्नोति। तदा देशभङ्गं कुलक्षयं ये न पश्यन्ति ते एव धन्याः। नो चेत् अति दुःखकरं भवति किल तत्सर्वम्। अतः धन्याः तात ये न पश्यन्ति देशभङ्गं कुलक्षयं ते एव धन्याः। अतः अहम् इतः गमिष्यामि इति वदति। पुनः this shloka is very important, very motivational also this shloka. ओ कः अतिभारः समर्थानां किं दूरं व्यवसायिनां को विदेशः सविद्यानां कः परः प्रियवादिनाम् इति अस्ति। अत्र अतिभारः इत्युक्ते अति कष्टम्। अति कष्टं समर्थानां, यः समर्थः भवति, समर्थाः भवन्ति, तेषाम् अति कष्टमपि किमपि भवति वा? न भवति किल। अतीव समर्थाः ते भवन्ति। इदानीं व्यवसायिनां ये निश्चयात्मकं बुद्धि भवति, ये सर्वमपि साधयितुं दृढनिश्चयाः भवन्ति, तेषां किमपि दूरमस्ति वा? दूरमस्ति, अहं न गच्छामि इति भीतिः न भवति। ते अतीव पराक्रमाः भवन्ति इति किं दूरं व्यवसायिनाम् इति वदति। पुनः विद्यावान् भवति चेत्, विद्यया सहितः भवति चेत् सविद्यः भवति सा वा। सविद्यानाम् इत्युक्ते विद्ययुक्तानां कोऽपि विदेशः न भवति। यत्र कुत्रापि गच्छतु सर्वत्र स्वदेशमेव व्यवहरति सः। किमर्थं चेत् विद्या यस्य अस्ति तस्य गृहं सर्वत्र गृहमेव भवति इति। को विदेशः सविद्यानाम् इति अस्ति। पुनः कः परः इत्युक्ते शत्रुः न भवति। कस्य शत्रुः न भवति? प्रियवादिनः शत्रुः न भवति। येषां मधुरवाक् भवति, येषां प्रियवादिनां तेषां कः शत्रुः भवति? शत्रुः कदापि न भवति। सर्वदा प्रियं वदति चेत् शत्रुः एव न भवति। एवं को अतिभारः समर्थानां किं दूरं व्यवसायिनां को विदेशः सविद्यानां कः परः प्रियवादिनाम् इति अस्ति। भवन्तः अनुवदन्तु, एतत् सम्यक् अस्ति। प्रथमं विविधानि पदानि वदामः, पुनः श्लोकरूपेण वदामः। कः अतिभारः, कृपया अनुवदन्तु। कः अतिभारः कः अतिभारः समर्थानां किं दूरं व्यवसायिनां
कः विदेशः कः विदेश विदेशः सविद्यानां सविद्यानां कः परः कः परः प्रियवादिनां प्रियवादिनां कः परः प्रियवादिनाम् इति श्लोकम् एवं भवति। कोऽति भारः समर्थानां किं दूरं व्यवसायिनां को विदेशः सविद्यानां कः परः प्रियवादिनाम् इति भवति। कृपया अनुवदन्तु। कोऽति भारः समर्थानां बोधिभारः समर्थानां किं दूरं व्यवसायिनां किं दूरं व्यवसायिनां व्यवसायिनां को विदेशः सविद्यानां को विदेशसविद्यां विदेशविद्यानां कः परः प्रियवादिनां। कः परः प्रियवादिनां प्रियवादिनां पुनः विद्वत्वं च नृपत्वं च नैव तुल्यं कदाचन। विद्वत्वं नृपत्वं समानं न भवति कदाचित् अपि। किमर्थं चेत् नृपत्वं राजा स्वदेशे पूज्यते राजा, परन्तु विद्वान् सर्वत्र पूज्यते। यथा भवन्तः सर्वे स्वदेशात् दूरं गच्छति, परन्तु सर्वत्र पूज्यते भवन्तः, पूज्यन्ते भवन्तः सर्वे। तद्वत् एवं नृपत्वं वा नायकत्वं वा राजा वा स्वदेशे एव पूज्यते। श्लोकद्वयं बहु सम्यक् अस्ति, नाम प्रेरणार्थकं भवति। तदेव अस्य विष्णुशर्मणः तदेव वैशिष्ट्यम्, अस्मान् सर्वान् प्रेरयति। यथा पराक्रमः, बुद्धिपराक्रमः अतीव मुख्यं जीवन साधयितुं सिद्धिं प्राप्तुम् इति एव तस्य लक्ष्यमपि तस्य। अतः एव राजकुमाराणाम् एतत् पञ्चतन्त्रमिति कथा अस्ति तत्। तर्हि कृपया अनुवदन्ति एतदपि। विद्वत्त्वं च नृपत्वं च विद्वत्त्वं च नृपत्वं च नैव तुल्यं कदाचन नैव तुल्यं कदाचन स्वदेशे पूज्यते राजा स्वदेशे पूज्यते राजा विद्वान् सर्वत्र पूज्यते। विद्वान् सर्वत्र सर्वत्र पूज्यते। पूज्यते। हिरण्यकः आह, एतत् काकः वदति। इदानीं हिरण्यकः आह, यदि एवं तर्हि यदि एवं तत् अहमपि त्वया सह आगमिष्यामि इति वदति। स्पष्टमस्ति भवतां सर्वेषां? मम अपि महत् दुःखं वर्तते इति वदति हिरण्यकः। इदानीं काकः वदति, भोः तव किं दुःखम् इति वदति। अति सरलमस्ति संस्कृतम्। अत्र पश्यामश्चेत् तव किं दुःखम् इति वदति। तत् कथय, तत् कथय, एतदपि अति सरलं वाक्यं। तत् कथय। तर्हि हिरण्यकः, भोः बहु वक्तव्यम् अस्ति इति वदति। किं बहु वक्तव्यम् अस्ति? अत्र विषये बहु वक्तव्यम् अस्ति। तत्र एव गत्वा सर्वं सविस्तरं कथयिष्यामि। विस्तारेण तत्र एव गत्वा अनन्तरं वक्ष्यामि। यतोहि इदानीं गच्छन् अस्ति भवान्, अहमपि गच्छन् अस्मि भवता सह, गन्तुम् इच्छामि भवता सह। तर्हि अनन्तरमेव विस्तारं कथयिष्यामि इति वदति। स्पष्टं किल एतावत्? तर्हि काकः आह, अहं भवता सह आगमिष्यामि इति वदति किल। अहमपि त्वया सह आगमिष्यामि इति वदति किल। इदानीं काकः वदति, अहं तावत् इत्युक्ते प्रथमम्, अहं तावत् आकाशगतिः यस्य भवति सः काकः। आकाशे खगः, खे गच्छति इति खगः किल। आकाशगतिः, तत् कथं भवतः मया सह गमनम्? एतत् स्पष्टमस्ति किल। अहं तावत् आकाशगतिः, मम गतिः आकाशे अस्ति। गतिः इत्युक्ते मार्गः, चलनम् इत्यादि। गतिः अनेके अर्थाः सन्ति। गतिः गम्यमपि अस्ति, मार्गः अपि अस्ति, चलनमपि अस्ति गतिः इत्युक्ते। तर्हि कथं भवतः मया सह गमनम्?
इति पृच्छति काकः। तर्हि हिरण्यकः स आह, यदि मम प्राणान् रक्षसि, यदि मे प्राणान् रक्षसि त्वं, तदा स्वपृष्ठम् आरोप्य, पृष्ठं भवतः पृष्ठमस्ति तत्र आरोप्य मां तत्र प्रापयिष्यसि। कथम् अहं त्वया सह गच्छामि इति चेत्, यदि मम प्राणान् रक्षसि भवान्, त्वं प्राणान् रक्षसि मम, तदा स्वपृष्ठम् आरोप्य मां तत्र प्रापयिष्यसि इति वदति। नान्यथा गतिरस्ति, अन्यथा मम गतिरस्ति वा? मम तु दुःखमस्ति, अत्र स्थातुं न शक्नोमि अस्मिन् देशे, अस्मिन् प्रदेशे, इत्युक्ते अत्र अस्मिन्, न अन्यथा मम गतिः अस्ति। तत्तु श्रुत्वा आनन्देन सह सा आनन्दं वायसः आह, काकः आह, यदि एवं तत् धन्यः अहम् इति वदति। इत्युक्ते मित्रमपि मया सह आगच्छति इति सन्तोषः भवति किल, अतः आनन्दं भवति। यत् भवता अपि सह तत्र कालं नयामि, इत्युक्ते न केवलं कूर्मेण सह, मम मित्रेण सह, मन्थरकेण सह, भवता अपि सह तत्र कालं नयामि। अहं संतापादिकान् अष्टौ संतापादिकान् अष्टौ उड्डीनगति विशेषान् वेद्मि। संपातादिकान् अष्टौ उड्डीनगतिः, उड्डीनगतिः इत्युक्ते उड्डयन मार्ग भेदाः बहुविधाः भवन्ति। उड्डयने कथम् आकाशे खगाः गच्छन्ति, विविधरूपेण गच्छन्ति किल, विविधरूपेण विन्यासेन गच्छन्ति किल, तादृश विविधान् विशेषान् संपातादिकान् अष्टौ भवन्ति। अष्टविधाः भवन्ति। तत् उड्डयनम्, आकाशे उड्डयनम् अष्टविधाः भवन्ति खगानां, विहङ्गानां। तत् समारोह मम पृष्ठम् इत्युक्ते तत्र आनन्दम् इति अर्थः अस्ति। उड्डयने एकमेव उड्डयनं गच्छामि चेत् आनन्दः न भवति किल, अष्टविध उड्डयनं तथा गच्छामि चेत् अतीव रोलर् कोस्टर् इव भवति। अतः आनन्देन गच्छामः। तदर्थं समारोह मम पृष्ठम्, आरोहतु मम पृष्ठम् आरोहतु, येन सुखेन, इत्युक्ते अष्ट उड्डीनगत्या सुखेन त्वां तत्सरः प्रापयामि। यत्र महासरः भवति तत्सरः प्रापयामि। हिरण्यकाः उड्डीनानां गतीनां नामानि श्रोतुमिच्छामि इति वदति। भवान् उक्तवान् तत् अष्टविधाः भवन्ति उड्डीनानां नामानि, तत् श्रोतुमिच्छामि इति वदति। इदानीं काकः आह, इदानीम् अष्टमं लघुसंज्ञकम् इति अत्र अस्ति। अष्टमं च ऊर्ध्वम् अष्टकम्। इदानीम् अष्टौ तानि वदति काकः। तत् किं चेत् संपातं विप्रपातं च महापातं निपातनं वक्रं तिर्यक् तथा चोर्ध्वम् अष्टमं लघुसंज्ञकम् इति वदति। अत्र किं भवति, किञ्चित् अहम् अत्र विवरणं करोमि। संपातम् इत्युक्ते समानभावेन पक्षद्वयं विस्तार्य, पक्षद्वयस्य अत्र चलनं न भवति, कम्पनं न भवति, विस्तार्य अचञ्चलं भवति पक्षद्वयं। तत् संपातं, समान भावेन पक्षद्वयेन
अचञ्चलेन पक्षद्वयेन यदा गच्छति तत् सम्पात उड्डीनम् इति वदन्ति। पुनः विप्रपातम् इत्युक्ते तत्र पक्षद्वयेन चञ्चलेन कम्पनेन चलनेन पक्षद्वयेन चलनेन उड्डयनं भवति, तत् विप्रपातम् इति कथ्यते। पुनः महापातम् इत्युक्ते उपरि वेगेन झटिति उपरि गत्वा पुनः वेगेन अधः पतनं, तत् महापातम् इति अस्य अर्थः। झटिति उपरि गत्वा पुनः वेगेन अधः आगच्छति चेत् तत् महापातम् इति ते वदन्ति। कदाचित् ईगल् अपि तथैव करोति, आहारं भक्त्वा इत्युक्ते आहारस्य भेदनं करोति चेत् उपरि गत्वा वेगेन राक् मध्ये तत् स्थापयति, मारयति अपि, तेन आहारं सर्वं शिथिलीभवति तस्य। महापातमिति तदस्ति। तृतीयमेतत् उड्डीनानाम् 8 नामानि, तृतीयं महापातं। निपातनम् इति चतुर्थं। तत्र किं भवति इत्युक्ते उपरि उपरि उड्डयनं न भवति, उपरि न किञ्चित् अधः एव, भूमेः समीपं, तथा भूमेः समीपम् उड्डनमेव निपातनम् इति उक्तम्। पुनः वक्रम् इत्युक्ते भवन्तः अपि जानन्ति किल, इत्युक्ते तत् वक्रं कर्व् भवति, कर्विलिनियर् मोशन्, केवलं तावदेव अस्ति। वक्रम् इत्युक्ते कर्विलिनियर् मोशन्, ऋजुना किञ्चित् कर्व् इति कथं वदन्ति, वर्तुलाकारमेव तादृशं। तिर्यक् इति षष्ठम् अस्ति। तिर्यक् इत्युक्ते यदा विमानमपि यदा टर्न् स्वीकरोति, भवन्तः जानन्ति यदा विमानं बिफोर् लैंडिंग विमानं किं करोति, यदा टर्न् भवति तदा एकं पक्षम् अधः भवति, अपरं पक्षं किञ्चित् उपरि गच्छति, समानं न भवति पक्षद्वयम्। एकं पक्षं समानरीत्या न भवति, एकं पक्षम् अधं भवति, अपरं पक्षं किञ्चित् उपरि भवति। तत् तेन किं भवति, टर्निंग मध्ये तादृशगमनं तिर्यक् इति अस्ति तस्य पक्षिणः। एवं सम्पातं, विप्रपातं च, महापातं, निपातनं, वक्रं, तिर्यक्, तथा च ऊर्ध्वम्। ऊर्ध्वम् इत्युक्ते मस्तकम् उपरि कृत्वा वर्टिकल्, तथा तदेव ऊर्ध्वम् अस्ति। तत् मस्तकम् उपरि कृत्वा गमनम्, उपरि गमनं, तदेव ऊर्ध्वम् इति तस्य सप्तमम् अस्ति। लघुसंज्ञकम् इत्युक्ते बहु किं तत् अनायासेन, इत्युक्ते यथा भारः एव नास्ति इति वत्, अनायासेन खेलनेन क्रीडया गमनं तत् भवति। अनायासेन लघु, यथा लघु किं भवति, फेदर् इव लघु गमनमेव लघुसंज्ञकम् इति अष्टमम् अस्ति। एवं सम्पातं, विप्रपातं च, महापातं, निपातनं, वक्रं, तिर्यक्, तथा चोर्ध्वम् अष्टमं लघुसंज्ञकम् इति हिरण्यकः पृच्छति। तत् काकः उड्डीनानां नामानि वदति। तत् श्रुत्वा हिरण्यकः तत्क्षणादेव तदुपरि समारूढः। इत्युक्ते तस्य आनन्दः भवति, इदानीम् अहं रोलर् कोस्टर् मध्ये गच्छामि इति आनन्देन तत् श्रुत्वा हिरण्यकः तत् क्षणात् एव, बहु सम्यक् अस्ति तत् क्षणात् एव इत्युक्ते तत्र पश्यतु, कवेः वचनं पश्यतु, श्रुत्वा तत् क्षणात् एव तस्य उपरि समारूढः। इत्युक्ते
तस्य आनन्दस्य तत् प्रकटनं कवेः अपि वचनानि तत्क्षणात् इति वदति कविः अत्र। सोऽपि नाम काकः अपि शनैः शनैः तम् आदाय, इत्युक्ते शनैः शनैः हिरण्यकम् आदाय सम्पात उड्डीन प्रस्थितः क्रमेण तत्सरः प्राप्तः। सो क्रमशः उड्डयनं कृत्वा कृत्वा सम्पात उड्डीन प्रस्थितः इत्युक्ते क्रमेण तत्सरः प्राप्तः। ततः लघुपतनकं मूषक अधिष्ठितं, लघुपतनकस्य उपरि मूषकः अधिष्ठित किल, अधितिष्ठति किल मूषकः, लघुपतनकं मूषकः अधितिष्ठति। इदानीं लघुपतनकं अधिष्ठितं विलोक्य तत् दृष्ट्वा दूरतः अपि देशकालवित् ज्ञानं सम्यक् अस्ति। कस्य? एतस्य मन्तरकस्य, कच्छपस्य, कूर्मस्य देशकालवित् अस्ति, सर्वं जानाति एतत्। एषः काकः असामान्यकाकः इति चिन्तयति। असामान्यः काकः, इट् इस् नाट् एन् आर्डिनरी थिङ्ग् इति, लेट् अस् नाट् worry about it. Is असामान्य काकः अयम् इति ज्ञात्वा सत्वरं जले प्रविष्ट. It doesn't care about that kaka. It just goes back into the water because this is not something different. It doesn't. It's weird. Asamanya kaka. This is weird. I don't want to get into this. Asamanya kaka ज्ञात्वा सत्वरं जले प्रविष्टः. So Kavi Tatkshanath Satwaram, these are very simple words by poet, but amazing in story narration. Mantaraka jale pravishtaha. Lagupatanakah api tirastha tarukotare. तीरस्थे किं भवति? वृक्षः भवति. तीरसमीपे वृक्षः भवति. तीरस्थ तरु वृक्षः कोटरे, वृक्षस्य कोटरं भवति. तस्मिन् कोटरे हिरण्यकं स्थाप्य, मुक्त्वा इत्युक्ते तत्र स्थाप्य, शाकाग्रम् आरुह्य, वृक्षस्य शाखायाः अग्रं भवति. शाकाग्रम् आरुह्य तत्र आरूढः काकः किं वदति? तारस्वरेण, उच्चस्वरेण, उच्चैः किं वदति? प्रोवाच वदति. किं वदति? भो मन्तरक आगच्छ आगच्छ इति वदति. भो मन्तरक आगच्छ आगच्छ, तव मित्रमहम् लघुपतनकः नाम. वायसः इत्युक्ते काकः. अहं लघुपतनकः नाम वायसः इति वदति. वायसः इति काकः. चिरात् इत्युक्ते अतिकाल अनन्तरम्, अतीव कालानन्तरं सोत्कण्ठः समायातः. सोत्कण्ठः इत्युक्ते यदा यदा भवन्तः वयमपि यदा बहु दूरं गच्छामः बन्धुं द्रष्टुं, प्रियबन्धुं गच्छामः, तदा कथं गच्छामः वयं? सोत्कण्ठः गच्छामः. नाम दर्शनेन एव कण्ठः अस्माकं उत्कण्ठः भवति. इत्युक्ते अतीव आनन्देन किमपि कण्ठात् वचनानि आगच्छन्ति. तथा एव सोत्कण्ठः इत्युक्ते अतीव प्रेम्णा इति अर्थः अस्ति. सोत्कण्ठः समायातः, अहम् आगतवान् अस्मि इति काकः वदति.
तर्हि तादृशप्रियं मित्रं मेलितुम् आगतवान् सोत्कण्ठः इत्युक्ते बहु प्रेम्णा अत्र आगतवान् इति कारणात् तस्मात् आगत्य आलिङ्गय माम् इति वदति। तादृशसम्बन्धः अस्ति तयोः मित्रयोः इति। तस्मात् आगत्य आलिङ्गय माम् आलिङ्गतु इति वदति। उक्तं च इदानीम् अत्रस्य मित्रस्य वैशिष्ट्यं वदति अस्मिन् श्लोके। एतदपि बहु सम्यक् अस्ति एतत् श्लोकम्। किं चन्दनैः सकर्पूरैः तुहिनैः किञ्च शीतलैः. Oh, this is another good word. Tuhinam is the snowflake. We always wondered what is a snowflake. The snowflake. Tuhinaha, tuhinam bhavati, tat shitalam bhavati kila. Anekaihi tuhinaihi shitalaihi tat saundaryam bhavati kila. Drashtumapi saundaryam bhavati. Punaha chandanani vayam लेपनं कुर्मः चेत् शरीरे चन्दनमपि किञ्चित् कर्पूरं तत्र योजयामः चेत् इतोपि बहु तत्र सुरभि तत् किं वदामि तत् चन्दनेन अस्माकं सुरभि इत्युक्ते किं तत् गन्धः सुगन्धः सौरभ्यं सौरभ्यं धन्यवादः सुगन्धं भवति किल तर्हि एतत् सुगन्धेन अपि अधिकं मित्रगात्रस्य सर्वे ते मित्रगात्रस्य इति शीतलैः तुहिनैः अपि सर्वे ते मित्रगात्रस्य कलां नार्हन्ति षोडशीम्. All these Sugandham and then this beautiful, snowflakes and all this is only a fraction. Kalam narhanti shodashim, 1/16th fraction. Kala is fraction. Shodashim is 1/16th. Narhanti itikte, it's not even fraction iti artha asti. Kalam nar. Atra bhashya madhye pashyama, sarve te mitra gatrasya iti pashyama bhashya madhye. Kinchit spashtam adhikam bhavati asmabhim. अत्रैव अस्ति सम्पात विप्रातम् अत्र भाष्यमध्ये अस्ति तत् सर्वं. किं चन्दनैः सकर्पूरैः तुहिनैः किञ्च शीतलैः सर्वे ते मित्रगात्रस्य कलां नार्हन्ति षोडशीम् इति पश्यामः. मित्रगात्रस्य इत्युक्ते मित्रशरीरस्य इति अस्ति अत्र. मित्रगात्रस्य तुहिनैः इत्युक्ते हिमैः हिमकणैः इति अर्थः अस्ति. सोत्कण्ठः इत्युक्ते तव दर्शन उत्सुकः तव दर्शनोत्सुकः इति. षोडश मात्रमपि कलां नार्हन्ति नाप्नुवन्ति इति अस्ति. तर्हि अत्र गच्छामः. स्पष्टमस्ति किल. किं चन्दनैः सकर्पूरैः तुहिनैः किञ्च शीतलैः सर्वे ते मित्रगात्रस्य कलां नार्हन्ति षोडशीम् इति एकं. तथा च केन अमृतमिदं सृष्टम्. एतत् अमृतं मित्रम् इति अक्षरद्वयम् अस्ति किल. मित्रम् इति अक्षरद्वयम् अस्ति तत् अमृतमेव अस्ति इति वदति. इदानीम् एतत् अमृतं केन सृष्टम् इत्युक्ते कः सृजति एतत् मित्रमिति पदं लोके कः सृजति कः सृष्टवान्. केन सृष्टम् इदं मित्रमिति अक्षरद्वयम् अमृतम् इदम् आपदां च परित्राणम् इत्युक्ते आपत्काले आपदां च सर्वेषां च परित्राणं रक्षणं भवति. शोक संताप भेषजं शोकं दुःखं संतापं यदा भवति तथा मित्रः कथम् आगच्छति चेत् यथा वैद्यः आगच्छति भिषक् भेषजं वैद्यः आगत्य व्याधि निवारणं करोति तथा दुःख संताप निवारणं मित्रं करोति इति
केन अमृतमिदं सृष्टं मित्रमित्यक्षरद्वयम् आपदां च परित्राणं शोकसन्तापभेषजम्। अग्रे गच्छामि। तत् श्रुत्वा निपुणतरं परिज्ञाय। निपुणतरम् इत्युक्ते किञ्चित् नैपुण्यम् उपयुज्य परिशील्य सम्यक् परिशील्य एषः काकः वा लघुपतनकः वा अन्यः वा इति निपुणतरं सूक्ष्मतरं दृष्ट्वा परिज्ञाय इत्युक्ते अभिज्ञाय इत्युक्ते रेकग्नैस्। इदानीं मन्तरकः रेकग्नैजस् काकः लघुपतनकः। सत्वरं सलिलात् निष्क्रम्य किं करोति मन्तरकः? सत्वरं जलात् बहिरागच्छति। निष्क्रम्य पुलकिततनुः आनन्द अश्रुपूरितनयनः मन्तरकः प्रोवाच। पश्यतु, मित्रस्य आगमनेन आनन्दः कथं भवति चेत् तनुः पुलकितः भवति, इत्युक्ते रोमाञ्चितं तनुः भवति, आनन्द अश्रुपूरितनयनः भवति मन्तरकस्य। मन्तरकः पुलकिततनुः आनन्द अश्रुपूरितनयनः मन्तरकः प्रोवाच, मित्र आलिङ्गय मां, चिरकालात् मया त्वं न सम्यक् परिज्ञातः। बहुकालम् अभवत्, अतः सम्यक् न परिज्ञातः पूर्वम्। इदानीम् अभिजानामि, परिजानामि, इदानीं जानामि इति वदति चिरकालात्। तर्हि अग्रिम सप्ताहान्ते पठिष्यामः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। हरि ओं। नमो नमः। धन्यवादः महोदय। सम्यक् धन्यवादः। भवतु। धन्यवादः। धन्यवादः।